ओम नमो भगवते वासुदेवाय. അഥ ദശമോധ്യായഃ. ഈ അധ്യായത്തിൽ പ്രഹ്ലാദ നരസിംഹ സംവാദ, പ്രഹ്ലാദന് വരപ്രദാനം, പ്രഹ്ലാദന്റെ രാജാഭിഷേകം, ഭഗവാന്റെ അന്തർദാനം, ത്രിപുര ദഹനാഖ്യാനം. നാരദോവാച ഭക്തിയോഗസ്യ തത്സർവം അന്തരായദയോർയാർഭകാക മന്യമാനോ ഹൃഷീകേശം സ്മയമാന ഉവാച. പ്രഹ്ലാദോവാച മാമാം പ്രലഭയോത്പത്യ ആസക്തം കാമേഷു തൈർവരേഹി തത്സംഗഭീതോ നിർവിണ്ണ മുമുക്ഷസ്ത്വാം ഉപാശ്രിതഃ ഭൃത്യലക്ഷണ ജിജ്ഞാസു ഭക്തം കാമേഷു അചോദയത്. ഭവാൻ സംസാര ബീജേഷു ഹൃദയഗ്രന്ഥിഷു പ്രഭോ നാന്യദാ അഖില ഗുരോ ഹഠതേ കരുണാത്മനഃ യസ്ത ആശീഷ ആശാസ്തേ ന സഭൃത്യാ ന വൈ വണിക് ആശാസാനോ ന വൈ ഭൃത്യാ സ്വാമ്യന്യാശിഷ ആത്മനഃ നാ സ്വാമി ഭൃത്യരാ സൗമ്യാം ഇച്ഛന്യോരാധി ചാശിഷഃ അഹത്വമഹമസ്ത്വദ്ഭക്തഃ ത്വം ച സാമ്യേന പാശയഃ നാനാദേഹാവയോരാർത്ത രാജസേവകയോരിവ യതി രാശിസമേ കാമൻ വരാം സത്വം വരദർഷഭ കാമാനാം ഹൃദയ സംരോഹം ഭവസ്തു വൃണേ വരം ഇന്ദ്രിയാണി മന പ്രാണ ആത്മാ ധർമ്മോ നിർമ്മതി ശ്രീ തേജസ്മൃതി സത്യം യസ്യ നശ്യന്തി ജന്മനാ വിമുഞ്ചതി യഥാ കാമൻ മാനവോ മനസി സിതാൻ തർഹേവ പുണ്ടരീകാക്ഷ ഭഗവത്തായ കൽപ്പതേ. നമോ ഭഗവതേ തുഭ്യം പുരുഷായ മഹാത്മനെ ഹരേ അത്ഭുതസിംഹായ ബ്രഹ്മണേ പരമാത്മനെ. നമോ ഭഗവതേ തുഭ്യം പുരുഷായ മഹാത്മനെ ഹരേ അത്ഭുതസിംഹായ ബ്രഹ്മണേ പരമാത്മനെ. നരസിംഹോവാച നൈകാന്തിനോ മേ മൈജിതോ he ശിഷാ ആശാസ്തേ അമുത്ര ചേ ഭവദ്വിദഗ അധാഭിമന്വന്തരം ഏതദത്ര ദൈതേശ്വരാണാം അനുഭുക്ഷഭോഗാന് കഥാമദീയജുഷമാണ പ്രിയസ്തം ആവേശമാമാത്മനി സന്ധമേകം സർവേഷു ഭൂതേഷു അതിയജ്ഞവീശം യജ്ഞസ്യ യോഗേനി ച കർമ്മഹിന്നൻ ഭോഗേന പുണ്യം കുശലേന പാപം കളേബരം കാലജവേന ഹിത്വാ കീർത്തിം വിശുദ്ധാം സുരലോകഗീതാം വിധായ മാമെഷ്യതി മുക്തബന്ധക സായേതേർകീർത്തിയേൻ മഹ്യം ത്വയാ ഗീതമിദം നരഃ ത്വം ച മാം സ്മരൻ കാലേ കർമ്മബന്ധാത് പ്രമുച്യതേ. പ്രഹ്ലാദോവാച വരം വരയ ഏതത്തേ വരദേശാൻ മഹേശ്വര യദനിന്ദത്പിതാ മേ ത്വാം അവിദസ്തേജ ഐശ്വരം വിദ്യാമമർഷയാ സാക്ഷാത് സർവലോക ഗുരും പ്രഭു ഭാതൃഹേതിമിഷാ ദൃഷ്ടി ത്വദ്ഭക്തേ മയി ചാഹവാൻ തസ്മാത് പിതാ മേ പൂയേത് ദുരന്താദൂരസ്ഥരാത് അഹാദ് പൂരസ്തേ ഭംഗ സംദൃഷ്ട തഥാ കൃപണ വത്സല. ശ്രീ ഭഗവാൻ വാച ത്രിസപ്തഭി പിതാ ഭൂത പിതൃഭി സഹ തേനഃ യत् സാധ്യസ്യ ഗൃഹേ ജാത ഭവാൻ വൈകുല പാവനഃ യത്ര യത്ര ച മദ്ഭക്ത പ്രശാന്ത സമദർശിനഃ സാധവാ സമുദാചാര തേ പൂയന്തപി കീകടാഃ സർവാത്മഹി ഹിംസന്തി ഭൂതഗ്രാമേഷു കിഞ്ചന ഉച്ചാവദേഷു ദൈത്യേന്ദ്രേ മദ്ഭാവേന ഗത്സ്പൃഹാഃ ഭവന്തി പുരുഷാ ലോകേ മദ്ഭക്താസ്തം അനുവ്രതാഃ ഭവൻ മേ ഖലു ഭക്താനാം സർവേഷാം പ്രതിരൂപദൃഗ് കുരുത്തം പ്രേതകാര്യാണി പിതൃഭൂതസ്യ സർവശഃ മദംഗ സ്പർശനേനാംഗ ലോകാന്യാസരി സുപ്രജാഃ പിതൃം ച സാന ആദിഷ്ടം യഥോക്തം ബ്രഹ്മവാദിഭിः മയാ വേശേ മനസ്താദ കുരു കർമാണി മത്പരഃ. നാരദോവാച പ്രഹ്ലാദോപി തഥാ ചക്രേ പൃഥിയത് സാംബരായിഹം യഥാഹ ഭഗവാൻ രാജൻ അഭിഷിക്തോ ദ്വിജോത്തമേഹി പ്രസാദ സുമുഖം ദൃഷ്ടാ ബ്രഹ്മാനരഹരീഹരി സുധാ വാഗ്ഭി പവിത്രാഭി പ്രാഹാഭവാദ്ഭിർവൃതഃ. ബ്രഹ്മോവാച ദേവദേവാഹില അധ്യക്ഷ ഭൂതഭാവന പൂർവജ ദൃഷ്ട്യാ ദേനിഹിത പാപ ലോകസന്താപനോ സുരാഗ യോസോ ലബ്ധവരോ മത്താനാവേദ്യോ മമ സൃഷ്ടിഭിः തപ യോഗ ബലാന്നദ സമസ്ത നിഗമാനഹൻ ദിഷ്ട്യാ സേദനയാ സാധു മഹാഭാഗവതോർഭകഃ ത്വയാ വിമച്ചിതോ മൃത്യോ ദിഷ്ടാർത്ഥം സമിതോധുന ഏതദ്വപുസ്തേ ഭഗവൻ ദായത പ്രേതാത്മനഃ സർവദോ. गोतृ संत्रस्याद् मृत्योरपि जिघांसद। नृसिंहोवाच मैवं वरो सुराणं ते प्रदये पद्मसम्भव वरे कूरनिर्गाणाम् अहिनम् अमृतं यद। नारदोवाच इत्युक्त्वा भगवान् राजन् तत्र अन्तर्ददे हरिः अदृश्ये सर्वभूतानां पूजितां परमेष्टिना तदा सम्पूज्य शिरसा ववन्दे परमेष्टिनं भवं प्रजापति देवान् प्रह्लादो भवत्कलाः तदा काव्यद्भिः सार्धं मुनिभिः कमलासनः दैत्यानां दानवानं च प्रह्लाद अग्रोत्पदि प्रतिनन्द्य ततो देवा प्रयुज्ये परमाशिषः सोदामानीयुराजन् ब्रह्मान्द्ये प्रतिपूजिताः एवं तौ पार्षदो विष्णो पुत्रत्वं प्रापितो दिदेहि हृदि स्थितेन हरिणा वैरभावेन तौ हतो पुनश्च विप्रशापेन राक्षसौ तौ बभूवधुः कुम्भकर्णादशग्रीवो हतौ तो रामविक्रमैः सेनायुधि निर्भिन्ने हृदयो रामसायकेहि तत्त्यो जगदुर्देहं यदा प्राक्तन जन्मनि ताविघात पुनर्जातो शिशुपालकर्षजयो हरो वैरानुबन्धेन पश्यतस्ते समीयदुः येने पूर्वकृतं यद् तद्राजान कृष्णवैरिणः जुगुस्तन्दे तदात्मान क्रीडपेश कृतो यदा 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 भगवद भक्त्या परमयाभिधा नृपश्चैतेदया साम्यं हरे हरे सच्चिन्तया ययुः आख्यातं सर्वमेदत्ते यन्मान्तां परिपृष्टवान् दमघोषसुधादीनां हरे साम्यम् अभिदुषा एषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतार कदा पुण्या वधो यत्रादिदैत्ययोः प्रह्लास्यानुचरितं महाभागवतस्य च भक्तिज्ञानं विरक्ति च यादात्म्यं दास वै हरेः स्वर्गस्थित्यपे ईशस्य गुणकर्मानुवर्णनं परावरेशस्थानानां कालेन विदयो महान् धर्मो भागवतानं च भगवान् येन गम्यते आख्यानेऽस्मिन् समानादम् आध्यात्मिकम् अशेषतः यायेदेर्पुण्य आख्यानं विष्णोभिर्योपबृंहितं कीर्तयेर् श्रद्धया सुप्ता कर्मभासेर्विमुच्यते एतद्यादिपुरुषस्य मिगेन्द्रलीलां दैत्येन्द्रयूथपवधं प्रेतपठेद दैत्यात्मजस्य सदां प्रवरस्य पुण्यं श्रुतानुभावम् अकुतो भयमेधि लोकम् ऊयं निर्लोके बदभूरिभाग लोका पुनान मुनयोऽभियन्ति येषां गृहान् आवसदीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गम् सा वा अयं ब्रह्म महद्विमर्गे कैवल्य निर्वाण सुखानुभूतिः प्रियं सुहृत्वा हनुमाதுलेये आत्मार्हणीयो विरिगुरुच नायस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयो भवन्निदं मौनेन भक्त्या वशमेन पूजितः प्रसादितां एष सा सात्वतां पतिः सा एष भगवान् राजन् वदनोर्विघ्नं यशः पुरा रुद्रस्य देवस्य मयेन अनन्दमायिना। राजोवाच कस्मिन् कर्माणि देवस्य मयोगं जगदीशितुं यदा चोपचिदा कीर्ति कृष्णेन अनेन कथ्यता। नारदोवाच निर्जितासुरा देवैः युधेनेनोपबृंहितैः मायिनां परमाचर्यं मयं शरणम् आययुः। सा निर्माय पुरं तिस्रा हैमीरैपयसिर्विभु दुर्लक्षावाय संयोगा दुर्वितर्के परिचिताः ताभिस्ते सुरसेनान्ये लोकं श्रीन् सेश्वरान् नृप स्मरन्तो नाशयां चक्रु पूर्ववैरम् अलक्षितः ततस्ते सेश्वरालोक उपासाद्येश्वरं विभो त्राहीनस्तखा नस्तवागान् देव विनिष्टां श्रीपुरालयेहि अदानुगृह्य भगवान् मा वैष्टति सुरान् विभु शरं धनुषि सन्ध्याय पुरुषु अस्त्रं व्यमुञ्चत तत्रोऽग्निवर्ण इषव उत्पेदु सूर्यमण्डलाद् यदा मयूखसन्दोहा न दृश्यन्ते पुरो यदः तैस्पृष्टा वसवः सर्वे निपेदु स्म पुरोगसः तानानीह महायोगी मया कूबरसोक्षिपद् सिद्धामृतरसस्पृष्टा वज्रसारा महोजसः उद्धस्तुर्मेह दलना वैदूदा इव भग्नयः विलोक्य सङ्कल्पं विमनस्कं विषध्वजं तदायं भगवान् विष्णु तत्रोपायम् अकल्पयेद्। वत्सा आसीत् तदा ब्रह्मा स्वयं विष्णुरयं हि गो प्रविश्य धुबरं काले रसकूभामृतं पपो ते सूराहि अभिपश्यन्त नानेष्यदन् विमोहिताः तद्विज्ञाय महायोगी रसपालान् इदं च गो स्वयं विशोकशोकार्तान् स्मरन् दैव गतिं च तां देवासुर नरोऽन्यो वा। नेश्वरास्तिह कञ्चन आत्मन्यस्य वादिष्टं दैवेनोपहितिं द्वयोः अदासो शक्तिभिः सोऽपि शम्भो प्रादानिकं व्यदाद् धर्मज्ञानविरक्ति हृदि तपो विद्या क्रियाद्भिः रथं सूदं ध्वजं वाहान् धनुर्वर्म शरादि यद् सन्नद्धो रथम् आस्थाय शरं धनुरुपाददे शरं धनुषि सन्ध्याय मूर्ते अभिजित् ईश्वरः ददाह तेन दुर्भेद्या हरोदा त्रिपुरो नृप दिवि दुन्दुभियानेदो विमान शतसङ्कुलः देवर्षि पितृसन्धि सिद्धेशा जयेति कुसुमोत्करैः अवाकिरन् जगुर्हृष्टा नरुदु च अप्सरो गणः एवं दत्ता पुरस्त्रिस्राः भगवान् पुरः नृप ब्रह्मादिभिः सूयमान स्वधामा प्रत्यबन्ध्यत एवं विधानस्य हरे स्वमायया विडम्बमानस्य निर्लोकमात्मनः वीर्याणि गीतानि ऋषिभिः जगद्गुरोः लोकान् पुनानि अपरं वदामि किम्। श्रीहरे नमः। इति श्रीमद्भागवते महापुराणे सप्तमस्कन्धे युधिष्ठिरनारद संवादे त्रिपुरविजयो नाम दशमोऽध्यायः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। जय सद्गुरुनाथ महाराज की जय।